श्रीगुरुभ्यो नमः। हरिः ओं। श्रीगणेशाय नमः। श्रीमात्रे नमः। ओं ह्रींकारपेटकमणिये नमः। श्रीमद्देवी भागवत महापुराण मूलपारायणं स्कन्दं 3 अध्यायं 25. ओं नमश्चण्डिकायै व्यासोवाच गत्वायोध्यां नृपश्रेष्ठो गृहं राज्ञः सुहृद्वृतः शत्रुजिन्मातरं प्राह प्रणम्य शोकसंकुलां मातर्न मया पुत्रः संग्रामे निहतः किल न पिता ते युधाचिच्छ शपेते शरणौ तथा दुर्गयातौ हतौ संख्ये न पराधो ममात्र वै अवश्यं भावि भावेषु प्रतिकारो न विद्यते न शोकोत्र त्वया कार्यो मृतपुत्रस्य मानिनी स्वकर्मवशगो जीवो भुङ्क्ते भोगान् सुखासुखान्। दासोऽस्मि तव भो मातः यथा मम मनोरमा तथा त्वमपि धर्मज्ञेन भेदोऽस्ति मनागपि अवश्यमेव भोक्तव्यं कृतं कर्म शुभाशुभं तस्मान्न शोचितव्यं ते सुखे दुःखे कदाचन दुःखे दुःखादिकान् पश्येत् सुखे पश्येत् सुखादिकम् आत्मानं शोकहर्षाभ्यां शत्रुभ्यामिव नार्पयेत् दैवादीनमिदं सर्वं नात्मादीनं कदाचन न शोकेन तदात्मानं शोषयेन्मतिमान् नरः यथा दारुमयी योषा नटादीनां प्रचेष्टते तथा स्वकर्मवशगो देहि सर्वत्र वर्तते अहं वनगतो मातः न भवं दुःखमानसः चिन्तयन् स्वकृतं कर्म भोक्तव्यम् इति वेद्मि च। मृतो मातामहोत्रैव विदुरा जननी मम भयातुरा गृहीत्वा मां निर्ययौ गहनं वनं लुण्डिता वस्त्रहीना तथा कृता पातेयञ्च हृतं सर्वं बालपुत्रा निराश्रया माता गृहीत्वा मां प्राप्ता भारद्वाजाश्रमं प्रति विदल्लोऽयं समायातः तथा धात्रेयिका बला मुनिपत्नीभिः दयायुक्तैः समन्ततः पोषिता फलनिवारैः वयं तत्र स्थिताश्रयः दुःखं न मे तदा ह्यासीत् सुखं नाद्य धनागमेन वैरं न च मात्सर्यं मम चित्ते तु कर्हिचित् निवारभक्षणं श्रेष्ठं राजभोगात् परन्तपे ददासि नरकं याति न निवाराशन क्वचित् धर्मस्याचरणं कार्यं पुरुषेण विजानता सञ्चित्येन्द्रियवर्गं वै यथा न नरकं व्रजेत् मानुष्यं दुर्लभं मातः खण्डेऽस्मिन् भारते शुभे आहारादिसुखं नूनं भवेत् सर्वासु योनिषु प्राप्यतं मानुषं देहं कर्तव्यं धर्मसाधनं स्वर्गमोक्षप्रदं नृणां दुर्लभं चान्ययोनिषु व्यासोवाच इत्युक्ता सा तदा तेन लीलावत्यति लज्जिता पुत्रशोकं परित्यज्य तामाहाश्रुविलोचना सा परादास्मि पुत्राहं कृता पित्रा युधाजिता हत्वा मातामहं तेऽत्र हृतं राज्यं तु येन वै न तं वारयितुं शक्ता तदाहं न सुतं मम यत्कृतं कर्म तेनैव न परादोऽस्ति मे सुत तौ मृतौ स्वकृतेनैव कारणं त्वं तयोर्न च नाहं शोचामि तं पुत्रं सदा शोचामि तत्कृतं पुत्र त्वमसि कल्याण भगिनी मे मनोरमा न च क्रोधो न शोको मे त्वयि पुत्रमनागपि कुरु राज्यं महाभाग प्रजा पालय सुव्रत भगवत्या प्रसादेन प्राप्तमेतदखण्डकं तदा कर्णवचो मातुः नत्वा तां नृपनन्दनः जगाम भवनं रम्यं यत्र पूर्वं मनोरमा न्यवसत् तत्र गत्वा तु सर्वानाहूय मन्त्रिणः दैवज्ञानतपप्रच्छ मुहूर्तं दिवसं शुभं सिंहासनं तथा हैमं कारयित्वा मनोहरं सिंहासने स्थितां देवीं पूजयित्वा सदाप्यहम्
स्थापयित्वासने देवीं धर्मार्थकाममोक्षदां राज्यं पश्चात् करिष्यामि यथा रामादिभिः कृतं पूजनीया सदा देवी सर्वै नागरिकैर्जनैः माननीया शिवा शक्तिः सर्वकामार्थसिद्धिता इत्युक्ता मन्त्रिणस्ते तु चक्रुर्वै राजशासनं प्रसादं कारयामासुः शिल्पिभिः सुमनोरमां प्रतिमां कारयित्वा मुहूर्ते शुभे दिने द्विजानौहूय वेदज्ञान् स्थापयामास भूपतिः हवनं विधिवत् कृत्वा पूजयित्वा देवतां प्रसादे मतिमान् देव्याः स्थापयामास भूमिपः उत्सवस्तत्र संवृत्तो वादित्राणां च निष्वनैः ब्राह्मणानां वेदघोषैः गानैस्तु विविधैः नृप व्यासोवाच प्रतिष्ठाप्य शिवां देवीं विधिवत् वेदवादिभिः पूजां नानाविधां राजा चकाराति विधानतः कृत्वा पूजाविधिं राजा राज्यं प्राप्य स्वपैतृकं विख्याता चाम्बिका देवी कोसलेषु बभूवः राज्यं प्राप्य नृपं सर्वं सामान्तकनृपानत वशो चक्रेति धर्मिष्ठान् सद्धर्म विजयी नृपः यथा राम स्वराज्ये अभूपति लीप पश्य रघुर्यथा प्रजानां वै सुखं तद्वन् मर्यादापि तथा भवत् धर्मो वर्णाश्रमाणां च चतुष्पादभवत् तथा नाधर्मे रमते चित्तं केषामपि महीतले ग्रामे ग्रामे च प्रसादां शक्रु सर्वे जनादिभाः देव्या पूजा तदा प्रीत्या कौसलेषु प्रवर्तिता सुबाहोरपि काश्यां तु दुर्गाया प्रतिमां शुभां कारयित्वा च प्रसादं स्थापयामास भक्तितः तत्र तस्या जना सर्वे प्रेम भक्तिपरायणाः पूजां चक्रुविधानेन यथा विश्वेश्वरस्य विख्याता सा बभूवात दुर्गा देवी धरातले देशे देशे महाराजा तस्या भक्तिर्व्यवर्तत सर्वत्र भारते लोके सर्ववर्णेषु सर्वथा भजनीया भवानी तु सर्वेषां भवत्तदा शक्ति भक्तिरता सर्वे मानिनश्चाभवन् नृप आगमोक्तैरथस्तोत्रैः जपध्यानपरायणः नवरात्रेषु सर्वेषु शक्रु सर्वे विधानतः अर्चनं हवनं यागं देव्या भक्तिपराजनाः इति श्रीमद्देवी भागवत महापुराणे अष्टादशसहस्रयां संहितायां तृतीयस्कन्धे देवी स्थापनवर्णनं नाम पञ्चविंशोऽध्यायः। ओं श्री जगदम्बार्पणमस्तु।